ताजमहल भवनस्य अतः तः कानिचन कानिचन दृश्यानि पश्यति। ताजमहल तु अत्र अस्ति एव पश्यतु। सिमेट्रिक् रीत्या सन्तुलन ज्यामितिः उपयुज्य बहु सम्यक् रीत्या ताजमहल निर्माणं तस्मिन् काले पश्यतु न्यूनातिन्यूनं पञ्चसहस्रवर्षपूर्वं ते कृतवन्तः। एतत् मन्दिरं वा मौसोलियं वा खबरस्तान् वा एतत्तु भिन्नविषयः, किन्तु एतस्य इञ्जिनियरिङ्ग् सिमेट्रि एतस्य पृष्ठे ये कार्यकर्तारः कार्यं कृतवन्तः एतत्तु बहु श्लाघनीयमेव। पश्यतु कियत् सुन्दरमस्ति, कियत् इञ्जिनियरिङ्ग् सिमेट्रि अस्ति, कियत् चिन्तनं कृत्वा ते तस्मिन् काले एतस्य निर्माणं कृतवन्तः इति तु श्लाघनीयकार्यमेव। शाहजहान् निर्माणं कृतवान् वा अन्य कोऽपि हिन्दुराजा निर्मितं वा इति किञ्चित् जनानां मतभेदः अस्ति एव, किन्तु पश्यतु कियत् सुन्दररीत्या यमुना नदीतटे एतस्य भवनस्य निर्माणम् अभवत् इति।